समये मंत्री स्वस्वभावानुगुणं सर्वमस्माकं हिताय इति अवदत्। क्रुद्धः महाराजः तं कारागारे बन्धनं कर्तुम् आदिष्टवान्। तदानीमपि मन्त्री सर्वमस्माकं हिताय इति वदन् कारागारम् अगच्छत्। एकस्मिन् दिने राजा मृगयार्थम् अरण्यम् अगच्छत्। विचित्रपुरुषमिव दृष्ट्वा वनेचराः तं दण्डयितुं स्वनायकस्य समीपं नीतवन्तः। महाराजस्य एका अङ्गुलिः नास्ति इति दयावान् वनेचराः नायकः तम् अत्यजत्। मन्त्रिणं वचनं श्रुत्वा राजा सत्यं ज्ञातवान्। गृहमागत्य मन्त्रिणं कारागारात् विमुच्य राजा पृष्टवान्, मम इदानीं सर्वं साधु हिताय अभवत्। भवतः कारागारवासः कथं साधुः इति अवदत्। तदा मन्त्री उक्तवान्, महाराजेन सह गमनेन ते वनेचराः माम् अङ्गुलिमन्तं बध्न्यूरे